पूर्वं वयं करणीसङ्कलनं व्यवकलनं दृष्टवन्तः। अद्य करणे गुणनं द्रक्ष्यामः। तर्हि अत्र तत् सूत्रम् उपयोक्तुं शक्यते। अव्यक्तवर्गकरणे गुणना सुचिन्त्यो व्यक्तोक्तखण्डगुणना विधिरेवमत्र। तत् सूत्रमेव अत्र नियोजनीयं। तर्हि वर्गेण वर्गं गुणयेद्भुजेच्च। तथा अत्र एकं विशेषसूत्रं दृष्टमस्ति। तत् सूत्रत्रयं मिलित्वा अत्र गुणनं कर्तुं शक्यते। पूर्वमत्र उदाहरणं पश्यामः। द्वित्रष्टसङ्ख्या गुणकः करण्योर्न्यस्तसङ्ख्या दशपञ्चरूपा वधं प्रचक्ष्वाशु विपञ्चरूपे गुणोऽथवा त्रयर्कमिते करण्योः। द्वित्रष्टसङ्ख्या गुणकः कः अस्ति? करणे द्वि करणे त्रि करणे अष्टसङ्ख्या गुण्यस्त्रिसङ्ख्या च सपञ्चरूपा। गुण्यः कः अस्ति? त्रिसङ्ख्या च सपञ्चरूपा वधं प्रचक्ष्वाशु विपञ्चरूपे। तदत्र द्वितीयम् उदाहरणं दृष्टमस्ति। पूर्वमेतावत् साधयामः। तर्हि अत्र करणे त्रयं गुणितं करणे द्वयं करणे षड् करणे त्रयं गुणितं करणे त्रयं रूपत्रयम् इति भवति। तस्य वर्गः एव जातः। मूलस्य वर्गः रूपं रूपत्रयं। तथैव अत्र करणे अष्टगुण्यते चेत् करणे चतुर्विंशतिः। तदनन्तरम् अस्माभिः किं कर्तव्यं? वर्गेण वर्गं गुणयेद्भुजेच्च इत्यत्र कार्यं। तत्र अस्माभिः वर्गः कृत्वा करणे 25 इति लिख्यते। तदनन्तरम् एतेन गुण्यते चेत् करणे 50 करणे 75 तथैव करणे अत्र गुण्यते चेत् करणे शतद्वयम्। तद्वत् तत्र यथा सम्भवं योगः भवति कार्यः। तत्र नयोः योगः कार्यः। तत्र योगं करणोर्महतिं प्रकल्प्य लघ्व्याहृतायास्तु इत्यादिना योगः क्रियते। अत्र पूर्वं लिखामः। रूपत्रयं नयोः योगः किं स्यात्? करणे चतुष्पञ्चाशत् अनन्तरम् अत्रापि योगः सम्भवति। तत् कृत्वा च अस्माभिः लभ्यते पूर्वमेव लिखामः। जायते अनन्तरम् उनयोः योगे कृते उनयोः च योगे जाते। अत्र कुत्रचिदपि योगः न सम्भवति। अतः अत्रैव एतदस्माकं गुणनफलम्। अग्रे सः किं वदति? गुणोऽथवा विपञ्चरूपे गुणोऽथवा त्रयर्कमिते करण्योः। अत्र द्वितीयम् उदाहरणमस्ति। गुणकः किमस्ति?
त्रि अर्क विधेये करण्यो गुणः विपञ्चरूपमस्ति च रूपं तदा गुण्यः सैव करणी त्रयं करणी पञ्चविंशतिः इत्यत्र किम् अत्र ऋणं रूपमस्ति इत्यत्र सूत्रमस्ति यत् कृतिस्वर्णयोः स्वं समूले ऋणे न मूलं क्षेयस्याः कृतित्वात् तर्हि पूर्ववत् धनमेव वर्गः स्यात् परं तथा नास्ति क्षयो भवेच्च क्षयरूपवर्गश्चेत् साध्यते सौ करणीत्वहेतोः ऋणात्मिकायाश्च तथा करण्यां मूलं क्षयो रूपविधानहेतोः इत्यत्र किमस्ति क्षयो भवेच्च क्षयरूपवर्गः क्षयरूपवर्गः क्षयो भवेत् चेत् तत् करणीत्वहेतुः एवं तस्य सूत्रस्य अपवादः कृतः करणीत्वहेतोः क्षयरूपवर्गः क्षयः स्यात् ऋणात्मिकायाश्च तथा करण्यां मूलं क्षयो रूपविधानहेतोः रूपविधानहेतोः ऋणात्मिकायाः करण्याः क्षयो मूलं स्यात् नाम अस्य रूपं कर्तव्यमस्ति चेत् अस्य मूलं धनं स्यात् तत्र ऋणकरणी पञ्चविंशतिः अस्ति चेत् तत्र धनं मूलं धनमूलं न स्यात् ऋणमेव मूलं स्यात् इति अत्र च ऋणमूलं न स्यात् धनमेव स्यात् यतः ऋणात्मिकायाः करण्याः मूलं क्षयो इति तस्य ऋणात्मिकायाः अकृतित्वात् तस्य मूलं नास्ति इत्यस्य सूत्रस्य पुनः अपवादः कृतः अस्ति अत्र गुणनार्थं तत्र करणी ऋणपञ्चविंशतिः लिख्यते तत्र च गुणनं क्रियते अत्र पूर्वं योगः सम्भवति उभयोः करण्योः योगः सम्भवति अतः क्रियते तत्र योगं करण्योर्महतिं प्रकल्प्य इत्यनेन करणी सप्तविंशतिः तत्र पुनः पूर्वात् गुणनं क्रियते यद्गुणिते सति करणी एकाशीतिः अत्र च करणीत्रयं गुणितं तर्हि करणी ऋणं पञ्चसप्ततिः तथैव एषः खण्डः समाप्तः एषः खण्डः करणी पञ्चसप्तत्युत्तरषड्शतं तथैव अत्र करणी ऋणं षड्शतोत्तरपञ्चविंशतिः अस्ति तर्हि अत्रापि ऋणं स्यात् तर्हि अत्र एतावत् लब्धम् अत्र यथा सम्भवं योगादिकं कुर्मः चेत् अत्र नयोः रूपे परिवर्तनं कृत्वा अत्र ऋणरूपपञ्चदश तथा 9 इति लभ्यते तत्र योगे इति स्यात् क्षयो स्वयोर्वाधकरणयोरन्तरमेव योगः इत्यनेन साध्यते चेत् अत्र 9 अधिकं ऋण 15 तत् ऋण 6 रूपे ऋण 6 इति लभ्यते एवमत्र द्वौ साधनं करणी सप्त
श्रुता तत्र पञ्चविंशतिः अस्ति तर्हि पञ्चविंशतिः इत्युक्ते षोडश षोडश तथैव अत्र पञ्चसप्ततिः ऋणं करणी इति अस्माकं लब्धम् उत्तरं। तर्हि अग्रिमपर्याये वयम् अस्य करणीनां भाजनं द्रक्ष्यामः। नमो नमः।